श्री गुरुभ्यो नमः हरिः ओम् श्री परमगुरुभ्यो नमः हरिः ओम् श्रीमदानन्दतीर्थभगवत्पादाचार्येभ्यो नमः हरिः ओम् श्रीमन्नारायणीयं दशकं 54 कालीयमर्दने गोगोपानाम् उज्जीवनवर्णनं तत्सेवोत्कः सौभरिर्नाम पूर्वं कालिन्यन्तर्द्वादशाब्दं तपस्यन् मीनव्रते स्नेहवान् भूगलोले तार्क्ष्यं साक्षात् अक्षतग्रे कदाचित् तद्वाहं तं सक्षुधं तृक्षसूनुं मीनं कञ्चिदक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालीयक्षेलदर्पात् सर्परातेः कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदां भोजभाज पक्षक्षिप्तद्दुरापं पयोगात् घोरे तस्मिन् सुरजानीरवासे तीरे वृक्षा वीक्षतक्षेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्ते न जातं काले तस्मिन्नेकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धाम ग्रीष्मभीष्मोष्मतप्त गोगोपाला व्यापिबन् क्षेलतोऽयं नस्य जीवान् विच्युतान्क्ष्मातलेतान् विश्वान् पश्यन् अच्युत त्वं दयार्द्रः प्राप्योपान्तं जीवयामासिथ द्राक् पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युथा गोपसङ्घाः दृष्ट्वाग्रे त्वां तत्कृतं तद्विदन्तः त्वामालिङ्गं दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवा क्षणेन स्वीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागावबृहो सर्वतो हर्षभाष्पं व्यामुञ्चन्त्यो मन्दमुन्दिन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं क्षेलवेगो मुकुन्देति उक्तो गोपैर्नन्दितो वन्दितो भूगो एवं भक्तान्मुक्तजीवानपि त्वं मुग्धाभाङ्गैरस्तरोगांस्तनोषि तादृग्भूतस्पीतकारुण्यभूमा रोगात्पाया वायुगेहादिवास श्रीमन्नारायणाखिलगुरो भगवन्नमस्ते श्रीहरये नमः।